ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तस्त्रीलिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्थे पाठे वयं तावत् जरा इति शब्दमादाय कांश्चन विशेषान् पठन्तः स्मः। गतपाठे तावत् तत्र जरसः जरसं जरसौ जरसः इत्यादीनि सर्वाणि अपि रूपाणि तत्र साधितानि। तत्र अस्माभिः विगतपाठे पठितमासीत् यत् प्रथमाविभक्तेः द्विवचने शीभावात् परत्वात् जरस् भवति। ततः षष्ठीविभक्तेः बहुवचने आमि सति नुटः परत्वात् जरस् भवति, जरसाम् इति रूपं भवति। ततः पक्षे हलादौ च रमावद्रूपाणि भवन्ति इति तत्र अस्माभिः पठितम्। किञ्च विशिष्टः कश्चन विचारः कः पठितः इति चेत् तत्रोक्तम् इह पूर्वविप्रतिषेधेन शीभावं कृत्वा, नाम प्रथमाविभक्तेः द्विवचने सन्निपातपरिभाषायाः अनित्यतां चाश्रित्य सन्निपातलक्षणो विधरनिमित्तं तद्विघातस्य, नाम तत्र आवन्तम् अङ्गम् आश्रित्य उत्पन्नः यः शी तद् सः शी इति आदेशः तस्य आबन्तस्य अङ्गस्य विघातकः न भवति इति यदि उच्यते तर्हि तथा न भवति, यतोहि एषा परिभाषा अनित्या वर्तते। तस्मात् अत्र अस्याः परिभाषायाः अनित्यत्वात् प्रकृते अयं शी जरस् इत्यस्य विघातकः भवत्येव, जरा इत्यस्य जरस् इति रूपेण विघातकः भवत्येव इति केचन कथयन्ति। तस्मात् जरसि इति प्रयोगः भवति इति तत्र कथयति। तन्निर्मूलं नाम इति उक्तं, नाम तद् भाष्यविरुद्धं वर्तते। ततः च अस्माभिः विशेषेण अग्रे पङ्क्तेः पठनाय तत्र अवतरणिकारूपेण कश्चन विषयः व्याख्यायां पठितः। तत्र उक्तं यत् जरसौ जरसाम् इत्यत्र औङ् आपः ह्रस्वनद्यापो नुट् इत्यपेक्षया परत्वात् अस्तु जरसादेशः। समीचीनं, यश्च अस्माभिः कृत एव। अस्तु च ङेङसि ङस्सु जरसे जरसः इत्यत्र याटम् अन्तरङ्गत्वात् बाधित्वा जरसादेशः, यश्च अस्माभिः कृतः एव, पूर्वं दृष्टः एव। अस्तु च ङौ जरसि इत्यत्र नित्यत्वात् अन्तरङ्गत्वात् याटं च बाधित्वा जरसादेशः, अयमेव च अस्माभिः कृतः। तथापि तस्य जरसादेशस्य स्थानिवत्वेन आबन्तत्वात् तदाश्रित्य एत्वशिभावयाडनुडागमाः कुतो न स्युः। तत्र एत्वं यदि स्यात् शीभावे सति तृतीया विभक्तेः नैव, एत्वं यदि स्यात् तत्र आङिचापः इत्यनेन खलु एत्वं क्रियते, नाम टायां परतः अपि च ओसि च परतः एत्वं यदि स्यात् तर्हि कथम् अनिष्टानि रूपाणि स्युः इति अस्माभिः ह्यः
एकं निदर्शनत्वेन दृष्टं, यथा तृतीया एव अस्ति। जरसे इति आदेशाः आदौ भवति, तदनन्तरं तत्र एत्वं कुर्मः स्थानिवद्भावमादाय तस्य आवन्तत्वम् इति मत्वा आङिचापः इत्यनेन तदा तत्र जर ए, जरस् इत्यस्य सकारस्य एत्वं स्यात्। जर ए आ, एवं खलु। जरै आ नाम वृद्धिः तत्र स्यात्। तदनन्तरम् आयादेशे सति जराय आ जराया इति एवं रीत्या अनिष्टानि रूपाणि स्युः। एवं सर्वत्र शीभावसन्दर्भे अपि, याडागमसन्दर्भे अपि, नुडागमसन्दर्भे अपि जरसादेशे आबन्तत्वं यद्वर्तते तत् स्थानिवद्भावेन यदि प्रसक्तं स्यात् तर्हि अनिष्टानि तु स्युः एव, परन्तु तत्र प्रश्नः क्रियमाणः वर्तते, कुतो न स्युः इति उच्यमानं वर्तते। अग्रे कथयति, किञ्च अनेन अग्रे च अस्माभिः पठितं, नाम इमाः एव पङ्क्तयः गतपाठस्य अन्ते पठिताः। अग्रिमविषयेण सह अस्माभिः इदानीं तत्र युक्तैः भाव्यम् इति कृत्वा अयं सर्वो पूर्वपक्षः पुनः सम्यक् समर्थव्यः वर्तते। अग्रे उक्तं, किञ्च अनेनैव न्यायेन नासिकाशब्दस्य, निशाशब्दस्य, पृतनाशब्दस्य च एत्वशीभावयाडनुडागमान् बाधित्वा पद्दन्नो मास् इत्यादिना न सन्निशन् पृत् इत्यादेशेषु क्रमशः कृतेषु तेषां स्थानिवद्भावेन आवन्तत्वमाश्रित्य एत्वशीभावयाडनुडागमाः प्रसज्येरन् इति शङ्कते। नाम इति एतादृशीं शङ्काम् उपस्थापयति मूले। ताञ्च शङ्कां वयम् इदानीं पठामः। अत्र पठित्वा क्रमशः अग्रे उक्ते सिद्धान्ते प्रविशामः। अयम् अजन्तस्त्रीलिङ्गप्रकरणस्य चतुर्थः पाठः प्रवृत्तः आसीत्। अधुना तावत् अजन्तस्त्रीलिङ्गप्रकरणस्य पञ्चमः पाठः, अग्रिमः पाठः अस्माकं क्रमे तत्र भवति आरब्धः। तत्र अग्रे कथयति, नाम किं शङ्कते, यद्यपि इत्यादिना तथापि इति मूले पश्यन्तु। तत् यद्यपि इत्यतः आरभ्य तथापि इत्यतः पूर्वं यः मूले उक्तः विषयः तं पश्यामः, पङ्क्तिं पश्यामः। सा पङ्क्तिः व्याख्यात्रा बोधिता वर्तते, परन्तु इदानीं मूलमपि पठामः। तत्र कथयति, यद्यपि जरसादेशस्य स्थानिवद्भावेन आवन्तत्वम् आश्रित्य औङापः, आङिचापः, याडापः, ह्रस्वनद्यापः, ङेरां नाम ङेः आप, आं नद्यां निभ्यः नाम आप नदी नी, सर्वत्र आप अस्ति, पश्यन्तु। प्रथमं तत्र प्रथमतया किं परिगणितं सूत्रम्, औङ आपः। सप्तमाध्यायस्य प्रथमपादस्य 18 सूत्रम् औङ आपः। आङिचापः तृतीयपादस्य अर्थात् सप्तमाध्यायस्य तृतीयपादस्य 500 सूत्रं। याडापः सप्तमाध्यायस्य तृतीयपादस्य 1300 सूत्रं। तत्रापि आपः आप इति सर्वत्र वर्तते। सम्यक्। ह्रस्वनद्यापो नुट् सप्तमाध्यायस्य प्रथमपादस्य 54 सूत्रं। ङेराप् तत्र सन्धिवशात् म श्रूयते, ङेनां सप्तमाध्यायस्य तृतीयपादस्य 1600 सूत्रं। पञ्चविधयः एते, औङापः, आङिचापः, याडापः, ह्रस्वनद्यापो नुट् ङेनां नद्यां निभ्यः। कथयति, जरसादेशस्य स्थानिवद्भावेन आवन्तत्वमाश्रित्य इति पञ्चापि विधयः प्राप्ताः। एते पञ्च अपि विधयः प्राप्ताः भवन्ति।
कथयति एवं नस निषपृत्सु तत्र पद्दन्नोमास् इत्यत्र नस निषपृत् इति एते ये आदेशाः क्रियन्ते नासिकापृतना नासिका निशापृतना इत्येतेषु इत्येतेषां शब्दानां स्थाने क्रमशः एते ये आदेशाः क्रियन्ते एवं खलु तत्रापि एते पञ्च अपि विधयः प्राप्ताः भवन्ति कथयति तथापि इति प्राप्ताः तथापि न भवन्ति पश्यन्तु तथापि इति स्थानीभूत आबन्ताश्रय एते विधयः एत्वादयः एवं खलु तत्र मूले उक्तं पश्यन्तु तथापि अनल्विधौ इति उक्तेः न भवन्ति इति एवं खलु नाम तत्र अनल्विधिः वर्तते नाम अल्विधिः तत्र वर्तते अल्विधौ स्थानिवद्भावः न भवति इति एवं खलु अल्विधौ स्थानिवद्भावः न भवति अल्विधिः वर्तते इति कृत्वा तत्र आबन्तत्वं यद् वर्तते तद् आबन्तत्वं जरसादेशे अतिदिष्टं न भवति आबन्तत्वं यदि जरसादेशे अतिदिष्टं न भवति तर्हि अयं जरस न आप अयं जरस यदि आबन्तत्वं न भजते तर्हि औ आपः आङ्जापः याडापः ह्रस्वनद्यापो नुटु ञेनामुज्ञाम्निभ्यः इत्यादयः विधयः अपि तत्र न प्रवर्तन्ते इत्युक्तम् समीचीनम् अत्र एतावत् श्रुत्वा नाम एतावत् समाधानं श्रुत्वा इदानीम् अत्र स्थानिवद्भावविचारः कश्चन विशिष्टः क्रियमाणः वर्तते युगपत् कांश्चन विषयान् आदाय वयम् अत्र चिन्तनम् अधुना करिष्यामः समीचीनम् अतः अत्र इदानीम् अतीव एकाग्रतया अग्रे श्रोतव्यं वर्तते व्याख्याम् अनुसरन्तः अग्रे गच्छामः कथयति परिहरति नाम शङ्कते आदौ शङ्कां करोति शङ्काम् उद्भाव्य अथवा शङ्कां कृत्वा ततः तस्याः शङ्कायाः परिहारं करोति इत्यर्थः समीचीनं किं परिहरति कथं परिहरति पश्यन्तु तथापि तस्य नाम तस्याः पङ्क्तेः सामान्यः अर्थः अधुना अस्माभिः दृष्टः अग्रे कथयन् अस्ति स्थानीभूत आबन्ताश्रयविधयः नाम स्थानिकः अस्ति जरा तस्य आबन्तत्वम् अस्ति खलु एवं तर्हि तद् आबन्तत्वम् आश्रित्य प्रवर्तन्ते ये विधयः अथवा आबन्तम् आश्रयः वर्तते येषां विधीनां ते विधयः आबन्ताश्रयविधयः आबन्तञ्च किं स्थाने वर्तते स्थानिकः जरा इति वर्तते अतः स्थानीभूत आबन्ताश्रयविधयः एते एत्वादिविधयः समीचीनम् अतः ते अग्रे तत्र उच्यते अतस्तेषु कर्तव्येषु नाम तेषु विधिषु कर्तव्येषु जरसाद्यादेशानां जरसादयः ये आदेशाः वर्तन्ते स्थानिवत्वं न सम्भवति जरस आदि इत्यनेन तदेव नस् निषपृत् इत्येते अपि अत्र अवगन्तव्याः ग्राह्याः
कथयति स्थानिवत्वं न सम्भवति। जरसाद्यादेशानां स्थानिवत्वमेव न सम्भवति। कुतः? अनल्विधौ इति तन्निषेधात्। अल्विधौ स्थानिवद्भावः न भवति इति निषेधात्। कथयति ततश्च जरसाद्यादेशानाम् आवन्तत्व अलाभात्, जरस नस निश पृत् इत्येते ये आदेशाः वर्तन्ते तेषाम् आवन्तत्वस्य अप्राप्तेः प्राप्तिः न जायते। आवन्तत्व अलाभात् एत्वादिविधयो न भवन्ति इत्यर्थः। एत्वादयः ये विधयः वर्तन्ते ते न भवन्ति। समीचीनम्। ते विधयः अत्र न प्रवर्तन्ते। समीचीनम्। ततः तर्हि इति सामान्येन उक्तम्। अधुना अत्र अस्ति कश्चन विशिष्टः विचारः अग्रे। अग्रे मूले पश्यन्तु, पङ्क्तिः अस्ति खलु, आप् इति प्रश्लिष्य आकाररूपस्य एव आपः सर्वत्र ग्रहणात्, एवं खलु। अतः सः विषयः इदानीम् अस्माभिः अत्र श्रोतव्यः वर्तते। कथयति ननु अल्त्वव्याप्य आकारत्वादिधर्मपुरस्कारेण, अथवा अत्र अकारत्वादिधर्मपुरस्कारेण इत्यपि कथयितुं शक्नुमः। ननु पश्यन्तु, ननु अल्त्वव्याप्य अकारत्वादिधर्मपुरस्कारेण स्थान्यलमाश्रित्य प्रवर्तमानः विधिः अल्विधिः इति। एवं खलु। अल्विधिः नाम अल्त्वं यस्मिन् व्याप्यं भवति, अथवा अल्त्वं यस्मिन् भवति, यस्मिन् कस्मिंश्चित् वर्णविशेषे। सम्यक्। तद् किम्? अकारत्वादि अथवा आकारादिः कश्चन वर्णः। तद्धर्मपुरस्कारेण नाम तस्मिन् यत् अल्त्वं वर्तते तद्गत अल्त्वाख्यः यः धर्मः वर्तते तद्धर्मं पुरस्कृत्य स्थान्यलम् आश्रित्य, स्थानीभूतः यः अल्, तं स्थान्यलम् आश्रित्य प्रवर्तमानः विधिः अल्विधिः भवति। एवं खलु उच्यते। कथयति न तु यथा कथञ्चित् अलाश्रयविधिरपि। यथा कथञ्चित् अलमाश्रित्य प्रवृत्तिः विधिः अपि तत्र अल्विधिः भवति इति न, परन्तु अल्त्वव्याप्य अकारत्वादिधर्मं पुरस्कृत्य, न यस्मिन् स्थानिनि एकाल्त्वं भवति, एवं खलु, अथवा अल्त्वधर्मः तत्र भवति, तत्र तादृशं स्थानिनम् आश्रित्य प्रवर्तमानः विधिः अल्विधिः भवति। एवं खलु। यथा कथञ्चित् अलाश्रयविधिः अपि तु अल्विधिः तत्र न भवति। यथा कथञ्चित् नाम तत्र एकः अल् न, बहवः यदि अलः भवन्ति तान् अलः आदायापि तत्र वयम् अल्विधिं वदेम इति न। नाम तत्र एकः अल्, तस्मिन् अल्त्वम् अपेक्षितम्। अल् नाम वर्णपर्यायः, एकः वर्णः तत्र अपेक्षितः भवेत्। सम्यक् सम्यक्। तत्रैव अल्विधिः भवति। अल्विधौ च स्थानिवद्भावः न भवति। समीचीनम्। अग्रे कथयति रामाय इत्यत्र सुपिच इत्यत्र सुपिच इति दीर्घाभावप्रसङ्गात् इति। एवं खलु। नाम
यः अल्वर्णः वर्तते तस्मिन् अल्त्वम् अपेक्षितम्। अल्त्वव्याप्यधर्मः अपेक्षितः। अल् नाम वर्णपर्यायः, यतः अयुण् इत्यत्र अकारादारभ्य हल् इत्यस्य लकारेण प्रत्याहारः साध्यते। तत्र सर्वेऽपि स्वराः सर्वाणि अपि व्यञ्जनानि अन्तर्भवन्ति। समीचीनं। किञ्च तत्र अल्त्वं यद् वर्तते तद् अल्त्वं कस्मिंश्चित् एकस्मिन्नेव वर्णे न भवति, बहुषु वर्णेषु अर्थात् अथवा सर्वेषु वर्णेषु अल्त्वं तत्र भवति। समीचीनं। यदि यथा कथञ्चिदपि अलाश्रयविधिं वदामः तर्हि रामाय इत्यत्र सुपि च इत्यनेन दीर्घः न भवति। एवं खलु, अदन्तस्य अङ्गस्य सुपि परतः दीर्घः स्यात् इति तस्य अर्थः अस्माभिः पठितः अजन्तपुल्लिङ्गप्रकरणे। राम य इत्यवस्थायां राम इति यद् वर्तते अदन्तम् अङ्गं तस्य अकारस्य स्थाने दीर्घः विहितः। राम य इति स च दीर्घः तदैव सम्पन्नः। यदा परतः यादेशः यः वर्तते तस्सः यादेशः ए इति, ए अर्थात् ङे इत्यस्य यः ए वर्तते तस्मिन् विद्यमानं सुप्तुधर्मम् आदाय प्रवृत्तम्। समीचीनम्। इदानीं तत्र पश्यन्तु, अत्र विशेषेण अल्विधेः अर्थः कुतः स्मार्यमाणः वर्तते, कुतः रामाय इति चर्चा आरब्धः वर्तते। तदेतदर्थं यदस्माभिः मूले या पङ्क्तिः अग्रे वर्तते प्रश्लेषविषयिणी, किं तत्र उक्तम्, आप् इति प्रक्रिया इति प्रश्लिष्य आकाररूपस्यैव सर्वत्र आपः ग्रहणात्, तस्याः अवगमनाय अत्र दृष्टान्तमुखेन व्याख्याता अस्मान् बोधयन् वर्तते। तर्हि आदौ सः कथयन् अस्ति, नाम अल्विधिः नाम कः इति सम्यक्तया भवन्तः बुद्धौ स्थापयन्तु। यद्यपि पूर्वं पठितं वर्तते तत् स्मारयन् अग्रे विवरणमत्र कथयन् वर्तते। नाम अल्त्वव्याप्य अकारत्वादि धर्मपुरस्कारेण स्थान्यलमाश्रित्य प्रवर्तमानः विधिः अल्विधिः भवति। कथञ्चिदपि यथा कथञ्चिदपि आश्रितः विधिः अल्विधिः तु न भवति। समीचीनं। किमर्थमिदमुच्यमानं वर्तते, अनयोः द्वयोः पङ्क्तयोः अग्रिमं विवरणं किञ्चित् पठित्वा इतोपि अस्माकं स्पष्टता तत्र भविष्यति। समीचीनं। कथयति, रामाय इति उक्तमेव, रामाय इत्यत्र सुपि च इति दीर्घाभावप्रसङ्गात्। ततः कथयति, तत्र हि दीर्घः ययादिसुपि परतः विधीयते। नाम रामाय इत्यत्र ययादिसुपि परतः भवेत् तदा दीर्घः विधीयते। केन? सुपि च इत्यनेन। अतो दीर्घो ञ इत्यनेन तत्र ञ इति अनुवर्तते। अतः कथयति, यादेशस्य च सुप्तुं स्थानिवत्वलभ्यं। नाम यादेशः यः वर्तते सः सुप्तुं तदा एव प्राप्नोति यदा तत्र स्थानिवद्भावः भवति। एवं खलु। कथयति, यादेशस्य च एकारः अल् स्थानी वर्तते। एवं खलु। यतः ङे इत्यस्य कः अवशिष्यते? ए अवशिष्यते। तस्य स्थाने खलु य इति आदेशः भवति। अतः एकारः अत्र स्थानी वर्तते। समीचीनम्। अग्रे कथयति, ततश्च दीर्घस्य स्वनिमित्तभूतसुप्त्वांशे। एवं खलु। दीर्घः नाम कः? सुपि च इति स्वनिमित्तसुप्त्वांशे, नाम तस्य स्वस्य निमित्तं स्वनिमित्तं, स्वस्य कस्य? स्वस्य दीर्घस्य निमित्तं किं? सुप्तुं तस्य निमित्तम् अस्ति। नाम सुपि च इत्यस्य कृते परतः सुप् अपेक्षितः भवति, ञयादिः सुप् अपेक्षितः भवति। कथयति, स्वनिमित्तभूतसुप्त्वांशे तदाश्रयत्वात्। नाम दीर्घः सुप्तुम् आश्रित्य प्रवर्तते। तदाश्रयत्वात् अनल्विधौ इति निषेधात्। नाम अल्विधौ स्थानिवद्भावः न भवति
इति निषेधात् दीर्घे कर्तव्ये नाम सुपि च इत्यनेन दीर्घे कर्तव्ये यादेशस्य स्थानिवत्वाभावेन नाम यादेशः स्थानिवद्भावं न प्राप्नुयात् एवं खलु तत्र एकः एव अल् वर्तते ए इति समीचीनं ततः किं स्यात् सुप्त्वाभावात् नाम सुप्त्वम् अस्मिन् यादेशे न प्रवर्तेत एवं खलु तस्मिन् परतः दीर्घो न स्यात् नाम तस्मिन् परतः दीर्घः न भवति इति कदा यदि यथा कथञ्चित् वयं तत्र अल्विधिं स्वीकुर्मः यथा कथञ्चित् अलाश्रयविधिः अल्विधिः भवति इति यदि वदामः तत्र विशिष्टः अर्थः ग्राह्यः अल्विधिः नाम कः तदत्र कथयति अग्रे नाम तत् यद् पूर्वमुक्तं तदेव अत्र कथयन् अस्ति किम् अल्त्वव्याप्य अकारत्वादिधर्मपुरस्कारेण अल्त्वं व्याप्यं वर्तते येषु अकारादिषु कथयति अल्त्वव्याप्य अकारत्वादिधर्मपुरस्कारेण स्थान्यलमाश्रित्य नाम स्थाने अल् यः वर्तते तम् आश्रित्य नाम तस्मिन् अल्त्वं वर्तते तच्च अल्त्वं केवले तस्मिन् एकारे एव नास्ति अन्येषु अपि वर्णेषु वर्तते समीचीनं स्थान्यलमाश्रित्य प्रवर्तमानः विधिः अल्विधिः इत्याश्रयणे तु न दोषः नाम एवं रीत्या अल्विधेः अर्थं यदि स्वीकुर्मः तर्हि तु दोषो न भवति कथयति दीर्घो हि यादेशस्थानीभूतम् एकारम् एकारत्वेन नाश्रयति एवं खलु यः दीर्घः वर्तते सः यादेशस्थानीभूतः यः एकारः वर्तते य इति आदेशः स्थानिकः एकारः तम् एकारत्वेन नाश्रयति कः दीर्घः केन उच्यते सुपि च इत्यनेन कथयति किन्तु सुप्त्वेन एव आश्रयति एवं खलु कथयति सुप्त्वं च अल्व्याप्यं न भवति सुप्त्वं च अल्त्वव्याप्यं न भवति एवं खलु भ्यामादावपि सत्त्वात् सुप्तं यद् वर्तते तद् एकस्मिन् एव अले अथवा एकस्मिन् एव अल्त्वे भवति इति नास्ति तत् सुप्तं तु भ्यामादौ अपि भवति वा न वा कथयति ततश्च दीर्घस्य अनल्विधित्वात् नाम तत्र तर्हि यः दीर्घः वर्तते तस्य अनल्विधित्वमेव वर्तते नाम तत्र अल्विधिः नास्ति अनल्विधिरेव वर्तते तस्मिन् कर्तव्ये नाम दीर्घे कर्तव्ये यादेशस्य स्थानिवत्वेन यादेशः यः वर्तते सः स्थानिवद्भावं प्राप्नोत्येव स्थानिवत्वेन सुप्त्वसम्भवात् तस्य सुप्त्वमपि भवति दीर्घः निर्बाधः अपि च दीर्घः यः भवति सः भवत्येव तत्र बाधः न जायते इति समीचीनम् अतः तत्र इदं द्रष्टव्यं वर्तते यत् सूत्रं वर्तते तस्य अपेक्षा का वर्तते सः स्थानिनम् एकेन अल्त्वेन अपेक्षते वा तत् सूत्रं स्थानिनम् अथवा स्थाने गतधर्मः यः वर्तते तस्य तद्गतधर्मः यः एत्वं वर्तते तद् एकम् एत्वम् आश्रित्य तस्य एकस्य एत्वस्य अपेक्षां सुपि च इति सूत्रं करोति वा न तत्तु सुप्त्वम् अपेक्षते तत् सूत्रं तु सुप्त्वम् अपेक्षते सुप्त्वं च यद् वर्तते सुप्तधर्मः यः वर्तते सः एकस्मिन् तत्र केवले चतुर्थी विभक्तेः एकवचने ए इति प्रत्यये एव नास्ति तत् सुप्तं तु
अन्यत्रापि वर्तते, भ्यामादिषु अपि वर्तते। अयं विचारः ज्ञेयः इत्यत्र अस्माभिः पूर्वं कृतः आसीत्, तत्रापि स्मृतः आसीत्, परन्तु विशेषेण अधुना अत्र किमर्थम् उच्यमानः वर्तते, यथा मूलपङ्क्तेः स्पष्टीकरणाय, सम्यक्तया बोधनाय अत्र एतद् निदर्शनत्वेन अथवा दृष्टान्तत्वेन व्याख्यात्रा गृहीतं वर्तते। समीचीनम्। अतः यादेशस्य स्थानिवत्वेन सुप्तु सम्भवात् दीर्घो निर्बाधः, नाम दीर्घः तत्र भवत्येव इति। तर्हि एतावद् बोधयित्वा, किमर्थम् एतावद् बोधितवान् अग्रे कथयति। प्रकृते च, पुनः प्रकृतमागच्छन्तु। एवं खलु, प्रकृते नाम जरसा देशपक्षे, एवं खलु। तत्र आवन्तत्वं नाम आदेशे स्थाने धर्मम् आश्रित्य आवन्तत्वात् आङ्चापः इत्यादयः विधयः प्राप्यमाणाः आसन्, तेन भवन्ति। कुतः? अत्र अल्विधिः वर्तते इति उक्त्वा, परन्तु अल्विधिः कथम् इति अत्र अस्ति प्रतिपाद्यमानं। कथयति तत्र अल्विधेः पूर्वमेव अत्र विघ्नं किञ्चित् उत्पद्यते, नाम अनल्विधित्वमेव अत्र वर्तते, अल्विधित्वं नास्ति इति रामाय इति एतद् उदाहरणमादाय प्रदत्तं वर्तते। नाम यथा रामाय इत्यत्र एकः एकारः अस्ति चेदपि तत्र तत् नाम तद् एकमेव अलम् आश्रित्य तत्र अल्विधिः न प्रवर्तते, परन्तु नाम तत्र एकमेव अलम् आश्रित्य तत्र अल्विधिः भवति, यतः स्थानिवद्भावः न प्रवर्तते, परन्तु तद्गतसुप्त्वं यद् वर्तते तत् सुप्त्वम् आश्रित्य तत्र अल्विधिः प्रवर्तते। सुप्तुम् आश्रित्य तत्र नाम अनल्विधिः प्रवर्तते, अल्विधिः नास्ति। अतः तत्र स्थानिवद्भावः भवति, स्थानिवद्भावस्य निषेधस्तु अल्विधौ भवति, अत्र अल्विधिः नास्ति। अल्विधिः कुतः नास्ति? यतः सुप्त्वं केवलम् एकस्य वर्णस्य, केवलस्य एकस्य एव वर्णस्य धर्मः नास्ति, सः तु बहुषु वर्णेषु विद्यमानः धर्मः वर्तते। अतः सुप्त्वं चेत् तत्तु स्थानिवद्भावेन अत्र लभ्यते एव, अतः सुपि च इत्यनेन दीर्घः भवति। तद्वत् किमपि किञ्चित् अत्रापि जायमानं वर्तते, तद् कथयति व्याख्याता। किं पश्यन्तु, प्रकृते च एत्वादिविधयः, आङिचापः इत्यादयः पञ्चविधयः ये अस्माभिः पूर्वं पठिताः, जरसादेशस्थानीभूत आवन्तत्वपुरस्कारेण सम्भवत् प्रवृत्तिकाः। जरसादेशस्य स्थानीभूतम् आबन्तत्वं कस्मिन् वर्तते? जरा इत्यत्र आबन्तत्वं वर्तते खलु, तत् स्थानीभूतं वर्तते। अतः आवन्तत्वपुरस्कारेण सम्भवत् प्रवृत्तिकाः। यथा तत्र एत्वमाश्रित्य, एत्वे सुप्तुं वर्तते, एत्वगतसुप्तुम् आश्रित्य यथा रामाय इत्यत्र स्थानिवद्भावेन सुपि च इत्यनेन दीर्घः क्रियते, तद्वत् प्रकृते अपि स्थानीभूतः यः शब्दः जरा इति, यथा तस्य स्थाने खलु अस्माभिः तत्र जरस् इति आदेशः उच्यते, जरा इत्यत्र च आवन्तत्वं वर्तते, तच्च आवन्तत्वं स्थानिवद्भावेन जरस् इति आदेशे प्रवृत्तं भवति। समीचीनं। स्थानिवद्भावेन जरस् इति आदेशे प्रवृत्तं भवति, तर्हि एते एत्वादिविधयः सम्भवत् प्रवृत्तिकाः भवन्ति। नाम एतेषाम् अत्र प्रवृत्तिः सम्भवति इति भावः। सम्भवन्ति प्रवृत्तिः येषां, ते सम्भवत् प्रवृत्तिकाः। कथयति आप्त्वं च समुदायधर्मः। नाम आप्त्वं यद् वर्तते सः एकस्य समुदायस्य धर्मः वर्तते, न त्वाकारमात्रस्य। एवं खलु,
केवलस्य आकारस्य एव आप्तुं नास्ति, आप्तुमिति कस्यचन समुदायस्य धर्मः वर्तते। यश्च एतेभ्यः पञ्चभ्यः विधिभ्यः अपेक्षितं, यच्च एतेभ्यः पञ्चभ्यः विधिभ्यः अपेक्षितं वर्तते। यथा सर्वत्र पश्यन्तु किमुक्तं, याडापः नैव आङ् इच्चा आरम्भात् पश्यन्तु, औङ् आपः आपपेक्षितः, औङ् अह नाम आ इत्यस्य एव केवल पञ्चमेन तत्र न प्रयुक्तः, आपः इति अपेक्षितं। समीचीनं। यद्यपि सत्यं तत्र पकारस्य ग्रहणं न कुर्मः, पकारस्य इतसंज्ञा भवति, तत् सत्यं, परन्तु सूत्रैः का अपेक्षा कृता? सूत्रैः तत्र केवलस्य आ इत्यस्य अपेक्षा न कृता वर्तते, तत्र अनुबन्धः अपि पठितः, आप् इति पकारः अपि अस्ति। आङि चापः इति पश्यन्तु, तत्रापि आपः परतः एव यः आङ् भवति तदा एव तत्र तेन एत्वं भवति। याडापः, आपः परतः एव ङितां याड् भवति। ह्रस्वनद्यापः, आपः परतः एव नुट् भवति। ङेः आप्, आवन्तात् परतः एव तत्र आं भवति। ङेरां नद्यां नेभ्यः, एवं खलु। ङेः नैव तत्र तु आमेव अस्ति। ङेः आं नद्यां निभ्यः, आमामां नदी आं निभ्यः, तत्र अपरः यः आम् अस्ति खलु अग्रे मध्ये श्रूयते, सः आं न, सः आप वर्तते। प्रथमः आं तु आमेव वर्तते, अतः पूर्वं मया प्रथमस्य आम् इत्यस्य कृते यदा आप इति उक्तं तत् परिष्कुर्वन्तु तस्मिन् सूत्रे, सा मम भ्रान्तिः इत्येव। ङेः आं नद्यापनिभ्यः, तत्र नद्यापनिभ्यः इत्यत्र सन्धिवशात् मकारः आगतः वर्तते। अस्तु अस्तु, तर्हि तथापि तत्रापि आप एव अपेक्षितः खलु, आ अपेक्षितः इति नोक्तम्, आप अपेक्षितः इत्युक्तम् एतैः पञ्चभिः अपि सूत्रैः। सम्यक्। तर्हि पश्यन्तु अत्र किं कथयति, आप्त्वं च समुदायस्य धर्मः नत्वाकारमात्रस्य। आ यः केवलः अवशिष्टः अनुबन्धविनिर्मुक्तः, टाप् चाप् डाप् इत्येतेषु आ यः अवशिष्टः, तस्य केवलस्य आप्त्वं वक्तुं न शक्नुमः, तस्य तु आत्वं वर्तते वा न वा? तस्य तु आत्वं वर्तते, तस्मिन् आत्वं वर्तते, आप्त्वं न वर्तते। आप्त्वं तु अनुबन्धसहितस्य, नाम पकारः यः अनुबन्धः इति संज्ञकः वर्तते, अनुबन्धसहितः यः आप वर्तते तस्मिन्नेव आप्त्वं वर्तते। अनुबन्धसहितः च यः आप, सः न एकः अल् वा न वा? एवं खलु। अतः तदेव कथयति, आप्तुं च समुदायधर्मः न तु आकारमात्रस्य। ततश्च कथयति, ततश्च एत्वादिविधीनाम् अनल्विधित्वात् तेषु, नाम तत्र अल्विधिः नास्ति, अनल्विधिः अस्ति, तेषु कर्तव्येषु जरसादेशस्य स्थानिवद्भावेन आवन्तत्वं दुर्वारम् इत्याशङ्क्याः। नाम तत्र आप्त्वधर्मं पुरस्कृत्य तत्र आप्त्वं यद् वर्तते, नाम तत्र आबन्तत्वं जरसादेशस्य जरसादेशस्य अपि च निश पृत् इत्यादीनाम् आदेशानाम् अपि तत्र आबन्तत्वं दुर्वारं, नाम वारयितुं न शक्यते इति। समीचीनम्। ए इति, नाम रामाय इत्यत्र ए इति सुपु वर्तते, अतः तत्र तदगतसुप्तुम् आश्रित्य स्थानिवद्भावः जातः। सुपि च इत्यनेन यथा दीर्घः कृतः स्थानिवद्भावम् आश्रित्य, तद्वत् प्रकृते अपि स्थानिनि विद्यमानं यद् आप्त्वं वर्तते, आबन्तत्वं तु जरा इति शब्दस्य वर्तते, तत्र च आप्त्वं नाम आपः स्थाने खलु एते पञ्चविधयः, नाम आपम् आश्रित्य खलु एते पञ्च अपि विधयः प्राप्नुवन्ति। अतः तत्र आप्त्वं कस्मिन् अनुबन्धसहिते आप इति इत्यस्मिन् आप्त्वं वर्तते।
यद्यपि सत्यं व्यवहारकाले अनुबन्धः न दृश्यते न च श्रूयते, तत्र आ इत्येव वर्तते, परन्तु सूत्रेषु तावत् अनुबन्धसहितस्य ग्रहणं कृतं वर्तते। याडापः, आङ्चापः, औङापः, ह्रस्वनद्यापः, ङेनां नद्यापनिभ्यः। समीचीनम्। अतः नाम अतः तत्र जरा इत्यत्र अन्ते आप् वर्तते, पकारस्य तु संज्ञा वर्तते, परन्तु सूत्रेषु तत्र पकारसहितस्य आप् इत्यस्य ग्रहणवशात् आप्त्वं तस्मिन् आकारे वर्तते। स च आप्त्वं च यद् वर्तते तद् सः एकः वर्णधर्मः नास्ति, तत्र वर्णद्वयम् अस्ति, आ अपि च प, भेदः एषः, पकारः न दृश्यते। समीचीनम्। अतः तत्र किं कथयति, जरसा देशस्य स्थानिवत्वेन आवन्तत्वं दुर्वारं कस्य, जरस इति आदेशस्य, एवमेव अन्येषु निश पृथ इत्यादिषु अपि आदेशेषु। तर्हि किं, तर्हि अनिष्टानि रूपाणि प्रसक्तानि भवन्ति इत्यर्थः। समीचीनम्। अनिष्टानि रूपाणि यदि प्रसक्तानि स्युः तर्हि तदेव जराया इति तृतीया एकवचने, जरसि इति प्रथमाद्विवचने, द्वितीयाद्विवचने च एवं रीत्या अनिष्टानि रूपाणि। सप्तम्यामपि तत्र नुडागमः स्यात्, जरसनाम् इति अनिष्टं रूपं स्यात्। एवं खलु। तर्हि अत्र मूले यदुक्तं किं, तथापि इत्यतः किं, तथापि अनल्विधौ इत्युक्तेः न भवन्ति, नाम अत्र अल्विधिः वर्तते, अतः एते पञ्च अपि विधयः अत्र न भवन्ति। कुतः? स्थानिवद्भावाभावात्, नाम स्थानिवद्भावः अत्र न भवन्ति, अतः। समीचीनं। तर्हि तद् यद् उक्तं मूले तस्य सिद्धिः कथं, नाम अत्र अल्विधिः एव वर्तते इति कुतः? तत्र व्याख्यायां तु विवरणेन पठ्यमानं वर्तते, ज्ञायमानं वर्तते, तत्र रामाय इति निदर्शनमपि प्रदत्तं यत् प्रकृते तु भोः अनल्विधिः वर्तते, अल्विधिः नास्ति, ततः स्थानिवद्भावः भवेदेव। स्थानिवद्भावः यदि भवेत् तर्हि आङ्चापः इत्यादयः, औङापः इत्यादि पञ्चविधयः तत्र सम्प्राप्ताः भवन्ति, अनिष्टानि रूपाणि प्रसक्तानि भवन्ति। तर्हि अत्र अधुना श्रोतव्यम्, एतावत् श्रुतं चेत्, मनसि च स्थापितं चेत्, तर्हि अग्रे इदानीं श्रोतव्यम्, अग्रिमसिद्धान्तस्य आरम्भात् पूर्वं श्रोतव्यम्। वस्तुतः अत्र अस्ति अल्विधिरेव, परन्तु केनचन उपायेन सः अल्विधिः अत्र प्रतिपाद्यते। कञ्चन उपायं पुरस्कृत्य सः अल्विधिः अत्र प्रतिपाद्यते। तर्हि कः सः उपायः येन अत्र अल्विधेः प्रतिपादनं भवतु, तस्मात् अत्र स्थानिवद्भावः न भवतु, तस्मात् तत्र एते पञ्चविधयः अनिष्टस्थलेषु प्रवृत्ताः न भवेयुः। सः उपायः अधुना अत्र उच्यमानः वर्तते। समीचीनं। कथयति आ आबित्यादिना व्याख्याता तत्र कथयति। पश्यन्तु मूले किमुक्तम्। आप् इति प्रश्लिष्य आकाररूपस्य एव आपः सर्वत्र ग्रहणात् इत्यनेन वचनेन अत्र अल्विधिः प्रतिपादितः भवति। कथयति आङ्चापः इत्यादिषु सवर्णदीर्घेण, नाम आङ्चापः इत्यत्र सर्वत्रापि पञ्चविधयः ये पठिताः, तत्र सर्वत्र आप् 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 इति पठितं वर्तते खलु। सम्यक्। इत्यादिषु सर्वत्र, नाम कथयति सवर्णदीर्घेण आप् इति प्रश्लिष्य,
नाम तत्र केवलः आ इत्येव नास्ति, तत्र आ आप् एवमस्ति सर्वत्रापि। आ आप् इति वर्तते, तत्र सवर्णदीर्घः कृतः वर्तते आप् इति। कथयति आप् इति प्रश्लिष्य आकाररूप आवन्ताश्रयणेन एत्वादयः विधीयन्ते इति। नाम अत्र प्रश्लेषः क्रियते। प्रश्लेषः नाम प्रकृष्टः श्लेषः। नाम तत्र अतिरिक्तः वर्णः कश्चन एकः पठ्यते आ इति। तस्य तत्र अतिरिक्ततया पठनस्य किं प्रयोजनम्? एतदर्थं सः अतिरिक्तः वर्णः तत्र पठ्यते यत् अत्र आपा केवलः आ एव ग्राह्यः। यद्यपि आपः पकारस्य इति संज्ञा भवत्येव, आ इत्येव अवशिष्यते, सत्यं, परन्तु तत्र यत्र नाम आङ्चापः इत्यादिभिः अथवा औङ् आपः इत्यादिभिः यानि कार्याणि क्रियन्ते तेषु कार्येषु कर्तव्येषु तत्र जरा इत्यस्य स्थाने जर्स् इति आदेशः यत्र जातः भवति तत्र आदेशः यः भवति जर्स्, सः स्थानिनि विद्यमानम् आप्त्वं न प्राप्नुयात् स्थानिवद्भावेन। सूत्रेषु आप आप इति सर्वत्र पठितं, परन्तु तस्य आपः आप्त्वेन ग्रहणं न स्यात्, केवल एक अल्त्वेन आ इत्यनेन एव ग्रहणं भवेत्। तदर्थं तत्र नाम इति ज्ञापनार्थं तत्र आकारप्रश्लेषकल्पना क्रियते। आकारप्रश्लेषः नाम तत्र आकारः अपि अस्ति इति भावः। इदमेव समाधानम् अस्ति। इदमवगतं चेत् अत्रत्यः विषयः अवगतः। समीचीनं। प्रश्लेषबलात् नाम तत्र अतिरिक्त आकारकल्पनात् इदं तत्र ध्वन्यते, इदं तत्र विशेषेण उच्यते। नाम अत्र आपं भवन्तः आप्त्वेन न गृह्णन्तु, आकारत्वेन केवल एकवर्णत्वेन एव अत्र गृह्णन्तु। समीचीनम्। अथ प्रश्लेषबलात् तत्र नैव अत्र आप्तुं न, अत्र आत्वम् एव वर्तते। केवलस्य तत्र स्थानिवद्भावस्य बाधनाय एषः उपायः, तावदेव, अन्यत् प्रयोजनं नास्ति। अन्यानि अपि प्रयोजनानि स्युः, परन्तु तत् पश्चात् पश्यामः। सद्यः अस्माकं सविधे स्थानिवद्भावस्य अवरोधः भवतु, अल्विधिः कथञ्चित् अत्र सम्प्राप्तः भवतु। तदर्थम् अत्र नैव भोः, अत्र आपा केवलः आ इत्येव ग्राह्यः, तत्र आप्तुन्न आत्वम् इत्येव तत्र मन्तव्यम्। एतदर्थं तत्र अतिरिक्तः आ इति प्रश्लेषेण पठ्यते। प्रश्लेषः नाम अतिरिक्तस्य तत्र वर्णस्य स्थापनं, कल्पना अथवा तत्र पठनम्, एवं किल। नाम एवं प्रश्लेषं तत्र विधाय अतिरिक्तम् आकारं तत्र पठित्वा सर्वत्र तत्र आ आप् इति वर्तते, तयोः तत्र सवर्णदीर्घः भवति। एवं प्रश्लेषं विधाय वस्तुतः एते एत्वादयः विधयः प्रवर्तन्ते, विधीयन्ते। क्व जरे, जरया, जरायै, जरायां, जराणाम् इत्यादिषु प्रयोगेषु। समीचीनं। कथयति ततश्च ते आकारत्वरूपेणाप्यापम् आश्रयन्ति इति। नाम ते विधयः आकाररूपेण अपि आपम् आश्रयन्ति इति कथयति। आकाररूपेण आपि आपम् आश्रयन्ति इति वा वक्तव्यम्, एवं खलु। ततश्च ते आकाररूपेण आपि नाम आपयः वर्तते तस्मिन्
आपम् आश्रयन्ति, आकाररूपेण अपि आपम् आश्रयन्ति इति न वक्तव्यम् अत्र। अन्यथा आप्तरूपेण अपि आपम् आश्रयन्ति इति भवेत्, तथा चेत् अल्विधिः स्यात्। अतः अत्र कथम् अवगन्तव्यमत्र, आकाररूपेण आपि आपम् आश्रयन्ति इति तेषाम् अल्विधित्वात्, नाम आपम् आरूपेण एव आश्रयन्ति, आ च इति एकः अल् वर्तते। इदं कथं प्रश्लेषबलात् सम्पन्नं, कथयति तेषाम् अल्विधित्वात्, नाम सर्वत्र ये आपः पठिताः वर्तन्ते तेषु सूत्रेषु, सम्यक् समीचीनं। तर्हि अल्विधित्वात् तेषु कर्तव्येषु, नाम तेषु विधिषु कर्तव्येषु, के विधयः? औङ् आपः आङि चापः इत्यादयः। जरसादेशस्य स्थानिवत्वात् आबन्तत्वं न सम्भवति। एवं खलु? नाम जरसादेशः यः वर्तते सः स्थानिवद्भावं पुरस्कृत्य आबन्तत्वं न प्राप्नोति, तस्य आबन्तत्वं न सम्भवत्येव। समीचीनम्। ततश्च अग्रे कथयति, एत्वादिविधयः अत्र न भवन्ति इत्यर्थः। एत्वादयः विधयः अत्र न प्रवर्तन्ते एव इत्येवं रीत्या अत्र समाधानं क्रियते। समीचीनम्। इति मूले आप् इति प्रश्लिष्य आकाररूपस्य एव सर्वत्र ग्रहणात्, सर्वत्र नाम एते पञ्चविधयः अत्र पूर्वं पठिताः ते एव न, एतान् पञ्चविधीन् अतिरिच्य अन्यानि यानि स्थलानि भवन्ति तेषु सर्वेषु अपि स्थलेषु एवं प्रश्लेषेण आपग्राह्यः इति। समीचीनं। कथयति अग्रे, प्रसङ्गादाः, प्रसङ्गवशात् अग्रे एतत् सम्बद्धम् इतोपि विचारम् अत्र कथयति। किं कथयति? एवमिति, मूले पश्यन्तु। एवं हल्ङ्याप् इति सूत्रे, हल्ङ्याभ्यो दीर्घात् सुतिस्पृक्तं हल् इति सूत्रं विस्तरेण अस्माभिः पूर्वं पठितं। तत्सूत्रे अपि आ आप् ङि ई इति प्रश्लेषात् अतिखट्वः निष्कौशाम्बिः इत्यादिसिद्धेः दीर्घग्रहणं प्रत्याख्येयम् इत्युक्तम्। अयं प्रश्लेषः आपः विषये एव न, तत्र ङि इत्यस्य विषये अपि मन्तव्यः। तत्रापि एकः अतिरिक्तः ईकारः वर्तते, ई इति। एवं खलु? नाम तत्रापि अयं प्रश्लेषः मन्तव्यः, सर्वत्र नाम सर्वत्र, अपि च न केवलस्य आपः एव विषये, ङि इति प्रत्ययस्य विषये अपि सर्वत्र अयं प्रश्लेषः मन्तव्यः। ङि इत्यत्र पश्चाद् वर्तते, आप् इत्यत्र पूर्वं वर्तते। ङि ई ङि इत्येव भवति, अथवा ङि ई ङकारसहितसंज्ञा भवति, ई इत्येव भवति। आ आप् पकारसहितसंज्ञायाम् आ इत्येव भवति, तत्रापि एवमेव अवगन्तव्यम् इति भावः। समीचीनं। यदि एवं तत्र प्रश्लेषः यदि सर्वत्र मन्यते, अपि च सर्वत्र आङः सन्दर्भे ङि इत्यस्य च सन्दर्भे सर्वत्र प्रश्लेषः अस्माभिः यदि क्रियते, तर्हि तत्र तस्मिन् सूत्रे, कस्मिन् सूत्रे? हल्ङ्याभ्यो दीर्घात् सुतिस्पृक्तं हल् इत्यत्र दीर्घग्रहणस्य अपेक्षा एव नास्ति। समीचीनं। तत् कथं नास्ति तद् इदानीं प्रतिपाद्यमानम् अस्ति, अस्माकं कृते बोध्यमानं वर्तते व्याख्यात्रा। परन्तु इदं स्मर्तव्यं यत् तत्र दीर्घग्रहणं किमर्थं कृतम् आसीत्, भवन्तः स्मरेयुः। तत्र प्रत्युदाहरणेषु अतिखट्वः निष्कौशाम्बिः
सम्यक्। तत्र अतिखट्वः इत्यत्र अन्ते अकारः वर्तते, सः आपः ह्रस्वत्वेन लब्धः वर्तते। समीचीनम्। अतिखट्वा खट्वा इति आकारः भवति, तस्य ह्रस्वत्वेन लब्धः वर्तते। सः अस्ति, सः आप एव, परन्तु ह्रस्वरूपः तस्य जातः ह्रस्वरूपं तस्य जातं वर्तते। सः आप दीर्घः नास्ति इति कृत्वा ततः परतः विद्यमानस्य सोर्लुक् न भवति, विसर्गः श्रूयते, नाम सुप्रत्ययः विसर्गत्वेन तत्र श्रूयते एव। एवमेव निष्कौशाम्बिः इत्यत्रापि इ इत्यस्य ह्रस्वः जातः वर्तते, नाम ङी इति यः आसीत् तस्य ह्रस्वः जातः वर्तते। अस्ति एषः अपि ङी एव, परन्तु अस्मात् परतः अपि, नाम ह्रस्वभूतात् ङी इत्यस्मात् परतः अपि सोः लोपः यथा न स्यात्, तदर्थं तत्र दीर्घग्रहणं कृतं वर्तते। क्व? हल्ङ्यादिसूत्रे। परन्तु यदि अत्र किम् उच्यमानं वर्तते, यदि प्रश्लेषः क्रियते, नाम आकारप्रश्लेषः ईकारप्रश्लेषश्च सर्वत्र आपः आपि सति ङी इत्यत्र च क्रियते, तर्हि तत् प्रश्लेषबलात् अत्र अभीष्टं यद्वर्तते, किं सोः लोपः नापेक्षितः, तल्लप्स्यते। अतः तस्मिन् सूत्रे अपि दीर्घग्रहणं न कर्तव्यम् इति अत्र उच्यमानं वर्तते। अपि च प्रश्लेषकल्पना केवलाय हल्ङ्यादिसूत्राय एव वर्तते इत्यपि नास्ति। प्रश्लेषस्तु बहुत्र अपेक्षितः। पश्यन्तु, पञ्चविधः एते अधुनैव ये अस्माभिः पठिताः, औङापः आङिचापः इत्यादयः ये विधयः पठिताः, तत्र सर्वत्रापि प्रश्लेषः अपेक्षितः वर्तते। अतः हल्ङ्यादिसूत्रे एव प्रश्लेषः वर्तते इति नास्ति। यदि कोऽपि एवं वदेत्, प्रश्लेषकल्पनायाम् अपि च तत्र दीर्घग्रहणे च लाघवं क्वापि नास्ति, प्रश्लेषकल्पनापेक्षया दीर्घग्रहणमेव क्रियताम् इति चेत् तथा न। प्रश्लेषः तत्र हल्ङ्यादिसूत्राय एव न, तस्य तु अन्यत्रापि प्रयोजनं वर्तते। अतः सर्वत्र कृतः प्रश्लेषः अत्रापि यदि क्रियेत, आ इत्यस्य इ इत्यस्य च, तर्हि निष्कौशाम्बिः अतिखट्वः इत्यादिषु प्रयोगेषु अपेक्षितं प्रयोजनं सेत्स्यति, तस्मिन् सूत्रे दीर्घग्रहणं कर्तव्यमिति नास्ति इति बोधयिष्यति व्याख्याता, सूक्ष्मतया बोधयिष्यति। ततः पूर्वं हल्ङ्यादिसूत्रे दीर्घग्रहणं किमर्थम् इति पुनः अतिखट्वः निष्कौशाम्बिः इति प्रयोगद्वयं साधयन् पठितां प्रत्युदाहरणव्यवस्थाम् अथवा पठिते एते द्वे प्रत्युदाहरणे पुनः स्मारयन्नस्ति व्याख्याता। वयं सम्यक्तया अत्रत्यां विचारम् एतां च पङ्क्तिम् अवगच्छेम इति एतदर्थम्। समीचीनम्। कथयति तत्र किं पश्यन्तु। एवमिति ततः अग्रे कथयति, नाम यथा आङिचापः इत्यादिषु, औङापः आङिचापः एते पञ्चविधयः पठिताः इत्यादिषु आप इति प्रश्लेषः, सम्यक्। एवं हल्ङ्याभ्यः इत्यत्र ङी ई, यथा ङी तत्र आदौ आगच्छति, आप अनन्तरम् आगच्छति, आप नाम सूत्रे ङी आदौ आगच्छति, हल् ङी आप एवं खलु तत्र छेदः। अतः ङी ई, अनन्तरं ङी आप अनयोः यणजातः वर्तते खलु, तत्र ङी इति कः, ङी ई इति अस्ति, आप इति अस्ति इति सवर्णदीर्घेण प्रश्लेषात् दीर्घग्रहणं प्रत्याख्येयं, नाम दीर्घग्रहणस्य प्रत्याख्यानं कर्तव्यम्, अनपेक्षा वक्तव्या इति अन्वयः, नाम इति पङ्क्तेः मिथः सम्बन्धः अत्र अस्ति। इतोपि विशेषः, तं विशेषं वयम् अद्यतनपठितं विशेषं मनसि संस्थाप्य अग्रिमपाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। कृतं विचारमेतं पुनः संस्मृत्य अग्रे पठिष्यामः अग्रिमपाठे। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च
अजन्तस्त्रीलिङ्गप्रकरणस्यास्य पञ्चमः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।